श्री परमात्मने नमः। अथ सप्तमोऽध्यायः ज्ञान विज्ञान योगः। श्री भगवानुवाच मय्यासक्तमनः पार्थ योगैर्युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञायसि तच्छृणु। ज्ञानं देहं सविज्ञानम् इदौ वक्ष्याम्यशेषतः। यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये यततामभिसिद्धानां कश्चिन्मा वेति तत्त्वतः। भूमिरापो नलो वायुः खं मनो बुद्धिरेव च। अहङ्कार इतीयं मे भिन्ना प्रकृतिरष्टधा। अपरेयमिदस्त्वन्यां प्रकृतिं विद्धि मे परां। जीवभूतां महाबाहो ययेतन्तहर्यते जगत्। एतत् योनीनि भूतानि सर्वाणीत्युपधारय। अहं कृष्णस्य जगतः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। रसोऽहमप्सु कौन्तेय भवास्मि शशिसूर्ययोः। प्रणवः सर्ववेदेषु सप्तः के पौरुषं नृषु। पुण्यो गन्धपृथिव्याञ्च तेजश्चास्मि विभावसौ। जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजमां सर्वभूतानां विद्धि पार्थ सनातनं। बुद्धिमतामस्मि तेजस्तेजविनामहं। फलं फलवतां चाहं कामरागविवर्जितं। धर्मा विरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावाः राजसास्तामसाश्रये। मत्त ये वेति तान् विद्धि न त्वहन्तेषु ते मयि। त्रिभिर्गुणमयैर्भावैः येभिः सर्वमिदं जगत्। मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। दैवी ह्येषा गुणमयी मम माया दुरत्यया। मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते। न मां दृष्टविनो मूढाः प्रपद्यन्ते नराधमाः। मायया बहृतज्ञानाः आसुरं भावमाश्रिताः। चतुर्विधा पठन्ते मां जनाः सुकृतिनोऽर्जुन। आर्तो जिज्ञासुरार्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते। प्रियो हि ज्ञानिनोऽध्यर्थम् अहं च मम प्रियः। उदारा सर्व एवैते ज्ञानी त्वात्मैव मे मतम्। आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम्। बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते। वासुदेवः सर्वमिति स महात्मा दुर्लभः। कामैस्तैर्हृदज्ञानाः प्रपद्यन्तेऽन्यदेवताः। तन्नियममास्थाय प्रकृत्या नियता स्वया। यो यायान्तनुं भक्तः श्रद्धया चिरुमिच्छति
तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहम्। सतया श्रद्धया युक्तः तस्याराधनम् ईहते लभते च ततः कामान् मयैव विहितान् हितान्। अन्धवत्तु फलं तेषां तद्भवत्यल्पमेधसाम्। देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि। अव्यक्तौ व्यक्तिमापन्नं मन्यन्ते मामभूतयः। परं भावं जानन्तः ममाव्ययमनुत्तमम्। नाहं प्रकाशः सर्वस्य योगमाया समावृतः। मूढो यन्नाभिजानाति लोको मामजमव्ययम्। वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन। इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप। येषां द्वन्द्वः कथं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ताः भजन्ते मां दृढव्रताः। जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृष्णम् आध्यात्मं कर्म चाखिलं साधि भूतादिदैवं मां साधि यज्ञं च ये विदुः प्रयाणकालेऽपि च मां देवयुक्तचेतसः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। ॐ श्रीपरमात्मने नमः। अथ अष्टमोऽध्यायः अक्षरब्रह्मयोगः। अर्जुन उवाच किं तत् ब्रह्म किमध्यात्मम् किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते। अधियज्ञः कथं गोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्म उच्यते। भूतभावोद्भवकरः विसर्गकर्म संहितः अधिभूतं क्षरो भावः पुरुषच्छादिदैवतम्। अधियज्ञोऽहमेवात्र देहे देहभृतावर अन्धकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति च मद्भावं याति नास्त्यत्र संशयः। यय्यौ वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तन्तमेवैधि कौन्तेय सदा तद्भावभावितः। तस्मात् सर्वेषु कालेषु मामनुस्मर युध्य च मय्यर्पित मनोबुद्धिः मामे वैश्यस्य संशयम्। अभ्यासयोगयुक्तेन चेतसा नान्यकामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन्। कविं पुराणामनुशासितारम् अनोरणीयां समनुस्मरेत्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसा सलेन भक्त्या युक्तो योगफलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सततं
सतं परं पुरुषमुपैति दिव्यं यदक्षरो वेदविदो वदन्ति विशन्ति यद्यतयो वीतराः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्त्यान्ध्यात्मनः प्राणम् आस्थितो योगधारणम् ओमित्येकाक्षरं ब्रह्म व्याकरन् मामनुस्मरन् यः प्रयादित्यजन् देहं स याति परमां गतिम् अनन्यचेताः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखकालयं शाश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिं परमां तदाः आब्रह्मभुवनान् लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रियुगसहस्रान्ताम् देहोरात्रविदो जनाः अव्यक्ताव्यक्तः सर्वाः प्रभवन्त्यः राघमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतक्रामास एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमेव वच पार्थ प्रभवत्यः रागमे परस्तस्मात् भावो यो व्यक्त्यो व्यक्त्यात् सनातनः यः सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तः तमाहुः परमां गतिम् यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः स परः पार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततं यत्र काले तनावृत्तिम् आवृत्तिं चैव योगिनः प्रयातयान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिर्यः शुक्लः षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनं तत्र चान्द्रमसञ्चोदिः यो हि प्राप्य निवर्तते शुक्लकृष्णे गतिहेते जगतः शाश्वते मते एकया यात्यनावृत्तिम् अन्यया वर्तते पुनः नैते श्रुति पार्थ जानान् यो हि मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत्पुण्यफलं प्रतिष्ठम् अत्येति तत्सर्वमिदौ विदित्वा यो हि परं स्थानमुपैति चात्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः। ॐ श्री परमात्मने नमः। अथ नवमोऽध्यायः राजविद्या राजगुह्या योगः। श्रीभगवानुवाच
इदन्तु ते गुह्यतमं प्रवक्ष्याम्ययनसूयवे ज्ञानविज्ञानसहितं यज्ञात्वा मोक्षयसे शुभात् राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमन्तव्यं सुसुखं कर्तुमव्ययम् अश्रद्धदानाः पुरुषाः धर्मस्यास्य परन्तप अप्राप्यमान् निवर्तन्ते मृत्युसंसारवर्त्मनि मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मस्तानि सर्वभूतानि न चाखण्डेष्वस्थितः न च मस्तानि भूतानि पश्य मे योगमैश्वरं भूतभृन्नं च भूतस्थः ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र को महान् तदा सर्वाणि भूतानि मस्तानीत्युपधारय सर्वभूतानि कौन्तेय प्रकृते यान्ति मामिका कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहं प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृष्णम् अवशं प्रकृतेर्वशात् न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनम् अशक्तन्तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते चराचरम् हेतुनानेन कौन्तेय जगति परिवर्तते अवजानन्ति मां मूढाः मानुषिण्डनुमाश्रितं परं भावमजानन्दः मम भूतमहेश्वरं मोहासा मोहकर्माणः मोहज्ञानविच्छेदसः राजसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजयन्त्यनन्यमनसः ज्ञात्वा भूतादिमव्ययं सततं कीर्तयन्तो मां यदन्तच्छत्रुतौ वृताः नमस्यन्तश्च मां भक्त्या नित्यायुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो माम् उपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं क्रतुरहैयज्ञः स्वताहमहमौषधम् मन्त्रोऽहमहमेवाज्यम् अहमग्निरहं हुतम् पिताहमस्य जगतः माता धाता पितामहः वेद्यं पवित्रमोङ्कारः ऋक्सामयजुरेव च कतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुकृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् तपाम्यहमवौ वर्षं निगृह्णाम्युत्सृजामि च अमुदं चैव मृत्युश्च सदसच्चाहमर्जुन त्रैविद्या मामसो मा बाहूतपापाः यज्ञैरिष्ट्वा सद्गतिं प्रार्थयन्ति ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान्ति विदेव भोगान् ते तं भुक्त्वा स्वर्गलोकौ विशालं क्षीणे पुण्ये मर्त्यलोकौ विशन्ति एवं त्रयी धर्मानुप्रपन्नाः तथा कथं कामकामा लभन्ते अनन्यासिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमौ वहाम्यहम्।
येऽप्यन्यदेवता भक्ताः यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम् अहं सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेन तस्य ते यान्ति देववृता देवान् पितॄन् यान्ति पितृवृताः भूतानि यान्ति भूतेज्याः यान्ति मद्याजिनोऽभिमां पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्तयुपहृतम् अश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्जुहोषि तदासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्ष्यसे कर्मबन्धनैः सन्न्यासयोः युक्तात्मा विमुक्तो मामुपैष्यसि समोऽहं सर्वभूतेषु न मे त्वेक्ष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अभिचेत्सुताराचारः भजते मामनन्यपाक् साधुरेव समन्तव्यः सम्यक् व्यवसितो हि सः क्षिप्रं भवति धर्माता शश्वच्छान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थव्यपाश्रित्य ये स्युः पापयोनयः स्त्रियो वैश्यास्तथा शूद्राः देवी यान्ति परां गतिं किं पुनर्ब्राह्मणा पुण्याः भक्ता राजर्षयस्तथा अनित्यमसुखल्लोकम् इमं प्राप्य भजस्व मां मन्मना भव मद्भक्तः मत्याजी मां नमस्कुरु मामे वैष्यसि युक्त्वैवम् आत्मानामत्परायणः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्ययोः नाम नवमोऽध्यायः। ओम श्री सर्वं कृष्णार्पणम्। धन्यवाद भगिनी।